हेलो। ओम नमो भगवते वासुदेवाय। षष्ठोध्याय ध्यान योग। श्री भगवान उवाच अनाश्रित कर्म फलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहो योगं तं विद्धि पाण्डव न हि असंगस्त संकल्पो योगी भवति कश्चन आरुरुक्षमुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मष्वनुषज्यते सर्वसंकल्पसन्न्यासी योगारूढस्तदुच्यते उद्धरेदात्मनात्मानं नात्मानम् अवसादयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णो सुखदुःखेषु तथा मानपमानयोः ज्ञानविज्ञानतृप्तात्मा कुटस्थो विजितेन्द्रियः युक्तो इत्युच्यते योगी समलोष्टाश्मकाञ्चनः शरीरमित्रारुदासीन मध्यस्थदेष्वबन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशेष्यते योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यतचित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं चेलाजिनो कुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यत चित्तेन्द्रियक्रिय उपविश्यासने जुञ्जात् योगमात्म विशुद्धये समङ्कायो शिरोग्रीवं धारयन् अचलं स्थिर संप्रेक्ष्य नासिकाग्रं स्वं दिशश्चाननवलोकयन् प्रशान्तात्मा विगतर्भिः ब्रह्मचारी व्रते स्थितः मनस्संयममच्चित्तो युक्तो आसीत् मत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाण परमां मत्संस्थामधिगच्छति न तस्नतस्तु योगस्ति न चैकान्तमनश्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्त स्वप्नावबोधस्य योग भवति दुःखः यदा विनियतं चित्तम् आत्मन्नेवावतिष्ठति निष्क्रिय सर्वकामेभ्यो युक्तो इत्युच्यते तदा यथा दीपो निवातस्थो निङ्गते सुपमा स्मृता योगिनो यत् चित्तस्य युञ्जतो योगमात्मनः। यत्रो परमते चित्तं
निरुद्धं योग सेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति सुखमत्यन्तिकं यत् बुद्धिग्राह्यम् अतीन्द्रियं व्यक्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः तं विद्या दुःख संयोग वियोगं योग संगितं सा निश्चयेन युक्तव्यो योग अनिविन्न चेतसा संकल्पो प्रभवान् कामान् तत्त्वा सर्वान् अशेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैर्परमे बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतनिश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्यैतत् आत्मन्नेव वशं नयेत् प्रशान्तमनसं येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतम् अकल्मषम् युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि इक्षते युगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजत्वेकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः। अर्जुनवाच योऽयं योगस्तया प्रोक्तो साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। श्री भगवान उवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते असंयतात्मनो योग दुष्प्रापो इति मे मति वश्यात्मना तु जतता शक्यवाप्तुम् उपायतः। अर्जुनवाच आयति श्रद्धयापेत योगाच्चलितमानसः अप्राप्य यो संसिद्धिं कांगतिं कृष्ण गच्छति क्वचिन्नो भय विभ्रष्ट छिन्नाभ्रममिव नश्यति अप्रतिष्ठ महाबाहो विमूढो ब्रह्मण पथि एतन्मे संशयं कृष्ण छेत्तुम् अरस्य अशेषतः तदन्नो संशयस्यास्य चेत्ता न हि उपपद्यते। श्री भगवान उवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकानुषित्वा शाश्वती समाः शुचिनां श्रीमताङ्गे योगभ्रष्ट विजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्हि दुर्लभतरं लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पूर्वदेहिकम् यतते च ततो भूय संसिद्धौ कुरु नन्दन पूर्वाभ्यासेन तेनैव ह्रियते यवशोऽपि स जिज्ञासुरपि योगस्य
शब्द ब्रह्माति वर्तते तद्यत्नार्यतमानस्तु योगी संशुद्ध किल्बिष अनेक जन्म संसिद्ध ततो याति परांगतिम तपस्सिद्धोऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्माद् योगी भवार्जुन। योगिनामपि सर्वेषां मद्गतेनान्तरात्मना शुद्धावान् भजते यो मां समे युक्तो तमो मतः। इति श्रीमहाभारते शतसहस्रं संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ध्यानयोगो नाम षष्ठोऽध्यायो। ओं यदक्षरं परिभ्रष्टं मत्त्राहीनं च यद्भवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादात् सुरेश्वरः। ओं तत्सत् ओं तत्सत् ओं तत्सत्।